ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। जीवभावः ಅಂದರೆ जीवभावः इत्यस्य अर्थः कर्तृत्वभोक्तृत्वं। कर्तृत्वभोक्तृत्वं न केनचित् प्रमाणेन सिद्ध्यति। जीवः कर्ता भोक्ता ज्ञाता इति स्वानुभवसिद्धमेव। अतएव स्वानुभवसिद्धत्वात् पुनः तत् सिद्धिः अनपेक्षिता। स्वानुभवसिद्धत्वात् पुनः सिद्धिरनपेक्षिता। अतएव कर्मकाण्डशास्त्रं लोकानुभवसिद्धं कर्तृत्वभोक्तृत्वरूपजीवभावम् अनूद्य अंगीकृत्य अभ्युपगम्य जीवभावम् अभ्युपगम्य कर्माणि विधत्ते। कर्माणि विदधाति कर्मफलञ्च उपदिशति। अनेन कर्मणा इदं फलं प्राप्यते। पुनर्जन्मापि उपदिशति। एवं शास्त्रप्रसिद्धः जीवभावः। ईश्वरः कः आदौ? ईश्वरः अस्ति इत्युक्ते ईश्वरः कः आदौ साधयितव्यः, प्रतिष्ठापयितव्यः। ईश्वरः कः इति सिद्धे सति तादृश ईश्वरः अस्ति इति साधयितुं शक्यते। तादृशः ईश्वरः अस्ति इत्युक्ते ईश्वरत्वं सिद्ध्यत्येव। पश्य, अत्र जीवः अस्ति इति स्वानुभवसिद्धः। तर्हि जीवस्य अस्तित्वं प्रमाणेन साधयितुं अपेक्षा नास्ति। प्रमाणेन साधयितुम् अपेक्षा नास्ति। कुतः? स्वानुभवसिद्धत्वात्। किन्तु ईश्वरस्य स्वानुभवसिद्धत्वं नास्ति। किन्तु अस्मत् जीवभावं जीवः जगच्च दृष्ट्वा अस्य कस्यचित् कर्ता भवेत्, चालको भवेत्, अस्य व्यवस्थापकः कश्चन भवेदिति अनुमातुं शक्यते। तत्रापि अनुमाने दोषाः सन्ति। दोषाः इत्युक्ते अनुमानम् अत्र नैयायिकाः अनुमानेन ईश्वरं साधयितुमिच्छन्ति। वेदान्तिनः ईश्वरसिद्धिः अनुमानेन न भवति इति आतिष्ठमानाः। अनुमानेन ईश्वरसिद्धिर्न भवति इति आतिष्ठमानाः ते तत्र दोषं प्रदर्शयन्ति, अनुमाने दोषं प्रदर्शयन्ति। एवं परस्परं चलति। किन्तु ईश्वरस्य अस्तित्वं शास्त्रोक्तम् अभ्युपगम्य कर्म व्यवहारार्थम् अभ्युपगम्य प्रवर्तते। तावदेव। अनूद्य प्रवर्तते, किन्तु तत् साधयितुं न शक्यते। नैयायिकास्तु अनुमानेनैव, अनुमानं द्विविधं तत्र शास्त्रोक्तलिङ्गेन स्वतन्त्रलौकिकलिङ्गेन। शास्त्रलिङ्गेन लौकिकलिङ्गेन ईश्वरसिद्धिर्भवति इति नैयायिका ब्रुवन्ति। किन्तु वेदान्तिनः व्यावहारिकदृष्ट्या ईश्वरत्वम् अङ्गीकृत्यैव, कुतः शास्त्रे ईश्वरत्वम् अङ्गीकृत्य सर्वं प्रतिपादितम्। अत एव ईश्वरत्वम् अङ्गीकृत्य प्रवर्तन्ते। तत् साधनाय विशेषप्रयत्नं न कुर्वन्ति। ईश्वरस्य साधनाय केन साधनेन? अनुमानेन न शक्यते, प्रत्यक्षेण नास्ति, केवल श्रुतिप्रमाणेन। श्रुतिस्तु अनुवदति ईश्वरास्तित्वं। किन्तु तत्र कश्चन न्यूनभेदः, अल्पभेदः। न्यूनभेदः इत्युक्ते अल्पभेदो अस्ति। मूलाविद्यावादिनः ईश्वरं नित्यपरोक्षं साधयितुमिच्छन्ति। ईश्वरः मायोपाधिकः, कर्मफलदाता, कर्ता सृष्टिकर्ता, सर्वज्ञः, सर्वशक्तिमान् इति उपाधिप्रयुक्तः ईश्वरः नित्यपरोक्षः इति मूलाविद्यावादिनो वदन्ति। नित्यपरोक्षः
किन्तु उपाधिरहितं ब्रह्म स तु सर्वेषाम् अपरोक्षः ब्रह्मज्ञानी अपरोक्षः अपरोक्षः तथापि ब्रह्मज्ञानी अपरोक्षः। अस्मिन् विषये श्री सच्चिदानन्देन्द्रस्वामिनो वदन्ति यो अस्माकं साक्षी वर्तते प्रमातुः साक्षित्वेन वर्तते कर्तृभोक्तृ प्रमातुः कर्तुः भोक्तुः प्रमातुः साक्षित्वेन यत् चैतन्यं वर्तते स एव ईश्वरः। ईश्वरं नित्यपरोक्षं न ब्रूयात्। ईश्वरः अस्माकम् आत्मा इव नित्यपरोक्षं न ब्रूयात् अस्माकम् आत्मा इव। अतएव साक्षिरेव ईश्वरः। साक्षिमेव उपाधिप्रयुक्त इत्युक्ते तत्रापि भेदः। ते मन्यन्ते ईश्वरः ब्रह्म इति परमात्मनः द्विविधत्वं प्रतिपादयन्ति मूलाविद्यावादिनः। ईश्वर एकः ब्रह्म द्वितीयः इति। ईश्वर एकः ब्रह्म द्वितीयम् इति। ईश्वरः सोपाधिकः। सदा स सोपाधिको वर्तते। स सृष्टिकर्ता स्थितिकर्ता लयकर्ता ईश्वरः। किन्तु उपाधिं परित्यज्य ब्रह्म भवति इति। तत्र ईश्वरत्वं पृथक् ब्रह्मत्वं पृथक् इति मूलाविद्यावादिनः। अत्र श्रीचरणैरुच्यते ईश्वरत्वं ब्रह्मत्वमिति दृष्टिभेद एव न तु तत्त्वभेदः। तत्त्वभेदो नास्ति। एंटिटी तत्त्वमित्युक्ते एंटिटी इति आङ्ग्लभाषायां ब्रूमः। एंटिटी भेदः। दे आर् नाट् टू एंटिटीस्। ईश्वरः अन्यः ब्रह्म अन्यदिति तत्र तत्त्वभेदो नास्ति। स एव ईश्वरः तदेव ब्रह्म। दृष्टिभेदेन ईश्वरत्वं वा ब्रह्मत्वं वा उच्यते। तत्रापि ईश्वरशब्दोपि अन्योपि विषयः प्रस्थानत्रयीभाष्यं सम्यक् अवलोक्य श्रीचरणैरुच्यते सच्चिदानन्देन्द्रस्वामिभिः। ईश्वरशब्दः ब्रह्मार्थेपि प्रयुज्यते। ब्रह्मशब्दोपि ईश्वरार्थे। ईश्वर ಅಂದರೆ सोपाधिक निरुपाधिक उभयोरर्थयोः ईश्वरशब्दः ब्रह्मशब्दः उभावपि समानार्थकतया पर्यायपदत्वेन भाष्यकारैः प्रयुज्यते। अनन्तरकाले व्याख्यानकाराः ईश्वरशब्दं सगुणोपासेन एव सगुणब्रह्मणि एव स्थिरतया प्रयुञ्जते। निबद्धं कुर्वन्ति। सगुणब्रह्मैव ईश्वरः इति। इक ब्रह्म इत्युक्ते निर्गुणमेव ब्रह्म। किन्तु भाष्ये अथवा उपनिषत्सु तथा प्रयोगो न दृश्यते। ब्रह्मशब्दोपि सगुणार्थे निर्गुणार्थे उभयत्रापि प्रयुज्यमानो दृश्यते। ईश्वरशब्दोपि निर्गुणार्थे सगुणार्थे उभयत्रापि प्रयुज्यमानो दृश्यते इति भाष्यकारः। साक्षात् भाष्ये दृष्टे सति भाष्यकारः निर्गुणं ब्रह्मापि ईश्वर इति वदति। तेन ईश्वरशब्दः निर्गुणं ब्रह्म सगुणब्रह्म उभयार्थयोः प्रयुज्यते। अतएव व्याख्यानकाराणाम् ईश्वरब्रह्म शब्दभेदः अर्थभेदः। शब्दभेदम् अर्थभेदं मनसि कृत्वा भाष्ये पठिते सति भाष्यपठनकाले क्लेशो भवति। अर्थावगमे क्लेशः अनुभूयते। कुतः ते व्याख्यानकाराः पदे पदे तत्र अत्र ईश्वरशब्दः अस्ति। अयम् ईश्वरशब्दः उपाधिपरित्यज्य निर्गुणब्रह्मार्थे लक्षार्थे उच्यते एवं वदन्ति। ईश्वरशब्दः केवलं सगुणब्रह्मणि इति स्थिरतया गृहीत्वा नियततया। स्थिरतया इत्युक्ते नियतं। नियतं मीन्स् डेफिनेट्। ईश्वरशब्दः सगुणब्रह्मणि एव नियतः इति मत्वा व्याख्यानकाराः यत्र निर्गुणब्रह्मार्थेपि ईश्वरशब्दः प्रयुज्यते ते वदन्ति लक्षार्थेन ग्राह्यम् इति मन्यन्ते।
सच्चिदानन्देन्द्रस्वामिनः ब्रुवन्ति लक्षार्थम् इति वाच्यार्थमिति न ग्राह्यं भाष्यकारस्य प्रयोगः एव तथा सर्वत्र ईश्वरशब्दः उभयार्थेषु प्रयुज्यते तथैव ब्रह्मशब्दोऽपि तथा प्रयुज्यते अत एव वाच्यार्थः लक्षार्थः एवं भेदः न कार्यः स भेदः व्याख्यानकारैः कृतः भाष्ये नास्ति इति वदन्ति। एतद् गृहीत्वा अन्योपि अर्थः सृष्टिस्थितिलयकर्ता कः ते व्याख्यानकाराः ब्रुवन्ति सृष्टिस्थितिलयकर्ता सगुणब्रह्म सोपाधिकब्रह्मैव मायोपाधिकब्रह्मैव तथा चेत अत्र महान् दोषो आयाति ब्रह्मसूत्रे द्वितीयसूत्रे प्रथमसूत्रे अथातो ब्रह्मजिज्ञासा ब्रह्मतत्त्वं प्रतिपादयामि इति प्रतिज्ञाय ब्रह्मविचारं कुर्महे इति प्रतिज्ञाय द्वितीयसूत्रे ब्रह्मलक्षणं ब्रुवन् ब्रह्मलक्षणं कुर्वन् सूत्रकारो ब्रूते जन्माद्यस्य यतः इति तेन किं भवति जन्माद्यस्य यतः इति सृष्टिस्थितिलयकारको यः तद्ब्रह्म इति तत्र व्याख्यानकाराणां प्रक्रियानुसारेण मूलाविद्यावादिनाम् अथवा व्याख्यानकाराणां प्रक्रियानुसारेण सगुणब्रह्मैव तत्र प्रतिपादितं भवति द्वितीयसूत्रे। एतद् गृहीत्वा थीबो जार्ज थीबो इति यो ब्रह्मसूत्रं जर्मन् भाषायाम् अनूदितवान् तदेव आङ्ग्लभाषायाम् अनूद्य सर्वत्र उपलभ्यते। दट् ईस्टर्न् सीरीस् इति मैक्स् मुल्लर् संपादने प्रकाशितं तट ईस्टर्न् सीरीस् नो ईस्टर्न् सीरीस् अल्ल ಅದಕ್ಕೇನು ಹೇಳ್ತಾರೆ ಟೆಕ್ಸ್ಟ್ ಆಫ್ ಈಸ್ಟ್ ಕರೆಕ್ಟ್ ಸೇಕ್ರೆಡ್ ಟೆಕ್ಸ್ಟ್ ಆಫ್ ಈಸ್ಟ್ ಎಂದು सो तत् ग्रंथमालायां सीरीस् इत्युक्ते ग्रंथमाला सेक्रेड बुक्स ऑफ द सेक्रेड टेक्स्ट ऑफ द ईस्ट इति ग्रंथमालायां दट् थीबो महाशयस्य जर्मन अनुवाद एव आङ्ग्लायाम् अनूद्य प्रकाश्यते। पूर्वं तदेव प्रसिद्धः आसीत् अनन्तरं द्वित्रा अनुवादाः आगताः पूर्वं स एव आसीत् बहुकालं दीर्घकालं स थीबो ब्रूते तत्र आक्षेपं करोति तस्य पीठिकायां ब्रह्मब्रवीमि इति प्रथमसूत्रे प्रतिज्ञाय ब्रह्मविचारितव्यः इति प्रतिज्ञाय सगुणब्रह्म किमर्थं प्रतिपादयति सूत्रकारः सगुणब्रह्म किमर्थं प्रतिपादयति इति आक्षेपं कृत्वा स्वयं निर्णयं करोति। अनेन सिद्ध्यति सूत्रकारस्य अभिप्राये सगुणब्रह्मैव ब्रह्म निर्गुणब्रह्म नास्ति तत् केवलं शङ्करकल्पितम् इति। एतदुक्तं किल एतदुक्तं किं पूर्वं मया तत्र कुतः ब्रह्मलक्षणं तत्र किं करोति सृष्टिस्थितिलयकर्ता इति। अत्र श्रीचरणानां समाधानं श्रीचरणाः समाधत्ते एवं समाधत्ते सृष्टिस्थितिलयकारकत्वं सगुणब्रह्मणि नियतो नास्ति नियत इति फिक्स्ड नियतो नास्ति सृष्टिस्थितिलयकारकत्वमपि निर्गुणब्रह्म प्रतिपादनसन्दर्भेऽपि उक्तमस्ति। अत एव ईश्वर ब्रह्मभेदः सगुणनिर्गुणभेदः इति उपनिषत्सु भाष्यकारे वा नास्ति तथा यथा व्याख्यानकारेषु दृश्यते। ते व्याख्यानकाराः किं ब्रुवन्ति सृष्टिस्थितिलयकारकं सगुणं ब्रह्म उक्त्वा लक्षार्थेन निर्गुणं ब्रह्म ग्राह्यम् इति वदन्ति। थीबो वदति तर्हि रामानुजपक्षस्य समीपः सगुणब्रह्मैव सूत्रकारस्य अभिप्राये सूत्रकारस्य मते सगुणं ब्रह्मैव ब्रह्म निर्गुणं नास्त्येव तत् बौद्धात् आनीतं शङ्करेण। अत एव शङ्कर एव सम्प्रदायात् बाह्यः बौद्धसिद्धान्तं वैदिकसम्प्रदाये आनीय वैदिकसम्प्रदायं नूतनमार्गे प्रावर्तयदिति। निर्गुण ब्रह्म उपनिषत्सु नास्ति सगुणमेव अस्ति इति।
अत एव रामानुजपक्ष एव वास्तविकवैदिकसिद्धान्तः निर्गुणब्रह्म बौद्धपक्ष बौद्धात् आनीतम् इति थीबो निश्चिनोति। तथा रामानुजमाध्वादयोपि तथैव वदन्ति शङ्करः बौद्धः एव अत्र इन्फिल्ट्रेट् अभूत् इति। इन्फिल्ट्रेट् इत्युक्ते वैदिकसम्प्रदाये प्रविष्टः मूलतः बौद्धसंस्कारमानीय वैदिकसम्प्रदाये प्रविष्टः न केवलं प्रविष्टः वैदिकसम्प्रदायं च किञ्चित् मलिनीकृतवान् किञ्चित् विकृतवान् इति विकारितवान्। शुद्धवैदिकसम्प्रदायस्तु सगुणब्रह्मैव। किन्तु भाष्ये अस्य समाधानम् अस्य परिष्कारः अस्य परिहारः श्रीचरणैः कृतः। प्रस्थानत्रये भाष्ये अधीते सति कुत्रचिदपि ब्रह्म ईश्वर भेदः कुत्रचिदपि नास्ति। सगुणब्रह्म ईश्वरशब्दः सगुणब्रह्मणि एव नियतः इति, ब्रह्मशब्दः निर्गुणब्रह्मणि नियतः इति उपनिषत्सु वा प्रस्थानत्रयभाष्ये वा नास्ति। सर्वत्र ब्रह्म ईश्वरशब्दयोः सगुणनिर्गुण उभयोः अपि शब्दयोः उभयार्थयोः प्रयुज्यते। उभावपि शब्दौ उभयोरर्थयोः प्रयुज्येते उभावपि शब्दौ। अतएव ईश्वरशब्दस्य अर्थः निर्गुणमपि भवति सगुणमपि भवति, ब्रह्मशब्दस्य अर्थः सगुणमपि भवति निर्गुणमपि भवति। सगुणनिर्गुणता तत्तत् प्रसंगानुसारेण दृष्टिभेदात् क्रियते। किन्तु ईश्वरः एकं तत्त्वं, निर्गुणब्रह्म द्वितीयं तत्त्वमिति तत्त्वभेदः निरन्तरं न क्रियते यथा व्याख्यानकारैः क्रियते तथा भाष्ये नास्ति। एवं गृहीते सति सर्वं युज्यते, सर्वम् उपपद्यते, दोषः नोत्पद्यते। एवमुक्ते सति यथा किमुच्यते रामानुजादीनां विशिष्टाद्वैतिभिः कृतः आक्षेपः, थीबो आदिभिः कृतः आक्षेपोपि निराकृतो भवति। अतएव भाष्यपठनकालेपि एवं भेदं न कुर्यात्। ईश्वरशब्दो वा ब्रह्मशब्दो वा एकस्मिन्नेव अर्थे परमात्मार्थे एव प्रयुज्यते। स परमात्मा तत्तत् प्रसंग हलो ಯಾಕಂದರೆ ಗಂಟೆ ಆಯಿತು ನನಗೆ ಫೋನ್ನಲ್ಲಿ ಏನೋ ಗಂಟೆ ಶಬ್ದ ಘಂಟಾನಾದ ಶ್ರುತಃ ಇತಿ ಪೃಚ್ಯತೆ। ಅಸ್ತು ईश्वर ब्रह्मशब्दौ एकस्मिन्नेव अर्थे प्रयुज्यते। प्रसंगानुसारेण सगुणो वा निर्गुणो वा। सृष्टिस्थितिलयकर्ता सगुण एव इति नियमो नास्ति, सोऽपि न नियतः। सृष्टिस्थितिलयकर्ता साक्षात् ब्रह्मैव, सृष्टिस्थितिलयकर्तारं साक्षात् ब्रह्मैव ब्रूते भाष्यकारः। अतएव जन्माद्यस्य यतः इति सूत्रेण ब्रह्मलक्षणमेव उक्तं, न तु सगुणब्रह्मणः लक्षणं। सगुणब्रह्म केवलम् उपासनार्थे गृह्यते। उपासना प्रसंगे तत्तत् उपाधिसहितं तत्तत् गुणसहितं तदेव ब्रह्म उपास्यते। अन्योपि शब्दः परब्रह्म अपरब्रह्म इति। अपरब्रह्म सदा सगुणब्रह्म भवति, परब्रह्म सदा निर्गुणब्रह्म भवति इति व्याख्यानकारः। यत्र यत्र अपरब्रह्म शब्दः प्रयुक्तः स तु सगुणब्रह्म एव भवितुमर्हति इति व्याख्यानकाराः, ईश्वर एव भवितुमर्हति सगुणब्रह्म एव भवितुमर्हति इति व्याख्यानकाराः साग्रहं ब्रुवन्ति। परब्रह्म इत्युक्ते केवलं निर्गुणब्रह्म इति, तदपि न नियतः, भाष्ये नियतो नास्ति। परब्रह्म सगुणब्रह्मापि कदाचित् परब्रह्म इति शब्देन उच्यते।
परब्रह्म इति सगुणब्रह्मापि परब्रह्म इति शब्देन उच्यते भाष्ये। अतएव केवल भाष्याध्ययने कृते अनन्तरकाले कल्पिताः अर्थाः त्यक्त्वा भाष्यं पठितव्यं भवति। नो चेत् भाष्यार्थग्रहणे क्लेशो भवति, भाष्यार्थस्य विकारोऽपि जायते, अन्यथा ग्रहणमपि भवति, भाष्यार्थः विकृतो भवति। अतएव अनन्तरकाले व्याख्यानकाराः कर्तुमिच्छन्ति चेत् तथा भेदं कुर्वन्तु नाम, अस्माकं नाग्रहः न विरोधः। यदि व्याख्यानकाराः तथा भेदं कर्तुमिच्छन्ति चेत् कुर्वन्तु नाम, किन्तु तदेव भाष्येपि नियतः, तदेपि भाष्येपि तथैव अस्ति इति भाष्यवाक्यानाम् अर्थं व्याख्यानकारैः कृत भेदानुगुण्येन भाष्यार्थं कर्तुमिच्छन्ति। तथा न कार्यं, कुतः भाष्ये तथा भेदो नास्ति, अपरब्रह्म परब्रह्म इति भेदो नास्ति। अतएव भाष्यपठनकाले भाष्यकारः यान् शब्दान् यस्मिन्नर्थे येषु अर्थेषु प्रयुक्तवन्तः स एव अर्थः ग्राह्यः। भाष्यपठनकाले व्याख्यानकाराणां भेदमानीय तत्र नारोपयितव्यः, इदमेव तात्पर्यम्। अस्तु, अत्र द्वितीयः ईश्वरः इति ब्रूते। अनेक प्राणिकर्म फलोपभोगयोग्य अनेकादिष्टानवल्लोकदेहनिर्माणेन लिंगेन यथा शास्त्र प्रदर्शितेन पुरप्रासादादि निर्माणलिंगेन तद्विषयकौशलज्ञानवान् तत्कर्ता तक्षादिरिव ईश्वरः सर्वज्ञो जगतः कर्ता इति जगतः कर्ता द्वितीयः चेतनः आत्मा अवगम्यते। द्वितीयः अत्र शास्त्रलिंगेन लौकिकलिंगेन उभयलिंगेन ईश्वरसिद्धिः क्रियते। अनेक प्राणिकर्म फलोपभोग, जगति अनेक प्राणिनः सन्ति, प्राणिनः जीवाः, अनेक जीविनः स्वस्वकर्म स्वैः कृत कर्माणां फलमुपभुञ्जते। प्राणिकर्म फलोपभोग, प्राणिभिः कृतानां कर्मणां विविध कर्मणां फलानां विविध कर्मणां फलानि ते उपभुञ्जते प्राणिनः। अतएव तेषां फलोपभोगयोग्यं। विविध फलानि एकस्मिन् लोके एकेन शरीरेण अनुभोक्तुं न शक्यन्ते। विविध फलानि विरुद्ध फलानि सन्ति पुण्यपापादयो। पुण्यपापे विविध रूपे सन्ति। किमपि कर्मफलं कपि जन्मनि अनुभवितुं शक्यते, किमपि कर्मफलं मनुष्यजन्मनि, किमपि कर्मफलं देवता जन्मनि। अतएव सर्वाण्यपि फलानि एकस्मिन्नेव लोके एकेन शरीरेण अनुभवितुं न शक्यन्ते। कुतः? कर्माणि विविधकर्माणि कृतानि। अतएव वयम् अनेकलोकान् अनेकजन्मानि किमर्थम् अङ्गीकुर्मः? वयं वैदिकाः हैन्दवाः सनातनधर्मिणः अनेकलोकान् अनेककर्मिणः कुतः अङ्गीकुर्वन्ति? कर्मणः कर्मसु भेदो अस्ति इति फलभेदः भवेदेव। कर्मभेदत्वात्, कर्मभेदस्य सत्वात् फलभेदोऽपि भवति। अतएव लोकभेदः जन्मभेदः। इस्लां क्रिस्तुमते कर्मणः प्राधान्यमेव नास्ति। सर्वेषां कर्मणां फलं ईश्वरे विश्वासस्य दृढीकरणमेव। तेषां बैबलुक्त उपदेशेषु अथवा कुरानुक्त उपदेशेषु दृढीकरणमेव। अतएव विश्वासेनैव लोकप्राप्तिः। एकमेव जन्म, एकैव लोकः, शाश्वतलोकः सोऽपि। कर्मानुगुण्येन चेत् शाश्वतं कथं भवति? सर्वेपि समानकर्म कर्तुं शक्नुवन्ति किम्?
यानि कर्माणि कुर्वन्ति तत् कर्मानुगुण्येनैव फलं भवति। अनन्तफलं कस्यचिदपि कर्मणः भवति किम्? अनन्तकर्म कश्चन कर्तुं शक्नोति किम्? अनन्तकर्म करोति चेत् अनन्तफलं भवति। अनन्तकर्म कथं भवति? सर्वाण्यपि कर्माणि देशपरिच्छिन्न कालपरिच्छिन्न प्रयत्नपरिच्छिन्न प्रयत्नानुगुण्येनैव भवति। सर्वमपि कर्म कस्मिंश्चित् देशविशेषे कस्मिंश्चित् कालविशेषे केनचित् प्रयत्नविशेषेणैव कर्तुं शक्यते। तत्र परिकराः अपि सन्ति। अंगभूतं मनसः संस्कारः मनोभावानुगुण्येन कर्मणः फलं भवति। सर्वेषां कर्मणाम् एकमेव फलं कथं भवति? अतएव अस्मत् सिद्धान्तः कर्मानुगुण्येन अस्ति हिन्दूमतं। तेषां कर्मप्राधान्यं नास्ति। विश्वासप्रधानं तेषां मतं, कर्मप्रधानम् अस्माकं मतम्। अतएव दट् बिलीफ् शब्दः फेत् शब्दः आनीय अस्मत् भाषायां विश्वासः इति वदन्ति, श्रद्धा इति वदन्ति। अस्मत् श्रद्धा शब्दस्य विश्वास शब्दस्य अर्थः अन्यः एव। तेषां बिलीफ् इत्युक्ते डाग्मा इत्येव अर्थः। बिलीफ् अथवा फेत् इत्यस्य अर्थः डाग्मा इत्येव अर्थः। डाग्माम् अङ्गीकुर्यात्। डाग्मा इत्युक्ते कश्चन काल्पनिकसिद्धान्तः, युक्तिविरुद्धसिद्धान्तः, तेषां ग्रन्थप्रोक्तः कश्चन सिद्धान्तः। सिद्धान्त इत्युक्ते थेरी। कश्चन सिद्धान्तम् अङ्गीकुर्यात्। तत्र विश्वासः इत्युक्ते मुखेन अङ्गीकुर्यात् तावदेव। मनसा अङ्गीकुर्यात् न वा न कश्चन पृच्छति। मुखेन अङ्गीकुर्यात्। तत् अङ्गीकरणस्य अङ्गीकृतस्य सूचनार्थं ते कमाण्ड्मेण्ट्स् सन्ति, आदेशाः सन्ति। तान् आदेशान् पालयेत्। एवमेवम् आदेशान् पालयति चेत् स अङ्गीकरोति इति विश्वासः दृढीभवति। विश्वास इत्युक्ते लायल्टी इत्युच्यते। आङ्ग्लभाषायां लायल्टी। तत् सिद्धान्तमहम् अङ्गीकरोमि। मनसि सन्देहाः जायन्ते एव। कुतः? युक्तिविरुद्धत्वात्, केवलग्रन्थमात्रेण उक्तत्वात्। प्रत्यक्षविरुद्धं युक्तिविरुद्धं। केवलं विश्वासं करोति, अत्यन्तपापी अपि शाश्वतस्वर्गम् अनुभवति। अत्यन्तपापी अपि केवलविश्वासमात्रेण शाश्वतस्वर्गं गच्छति। किमयं विश्वसितुं शक्यते? युक्तिविरुद्धः। युक्तिविरुद्धस्य सत्वात् सन्देहः पुनः पुनः मनसि जायते। तेषां सर्वेषां सन्देहः पुनः पुनः जायते एव सन्देहः। कुतः? युक्तिविरुद्धत्वात्। तथापि ते अहम् अङ्गीकरोमि इति असकृत् वक्तव्यं। पदे पदे वक्तव्यम्, अहं तदेव अङ्गीकरोमि, तदेव सिद्धान्तम् अङ्गीकरोमि इति। अतएव तव अङ्गीकारः अन्यद्वेषेण, हिन्दुमतद्वेषेण स अङ्गीकारः दृढीकर्तव्यः। भानुवारे तत्र गत्वा किमपि येसुम् अङ्गीकरोमि, अङ्गीकरणस्य सूचकं किमपि द्वित्रा सूचकानि सन्ति। तत् सूचकानि आचरति। अन्यस्य द्वेषं स्पष्टं प्रतिपादयेत्। तत् डाग्मातः विरुद्धम् अन्यसिद्धान्तस्य द्वेषं स्पष्टं प्रतिपादयेत्। अन्यद्वेषेण तस्य विश्वासः दृढीभवति। कुतः? युक्तिविरुद्धः। मनसि सन्देहः असकृत् उत्पद्यते एव, निरन्तरं, न केवलम् असकृत्, निरन्तरं सन्देहः उत्पद्यते एव। किं कार्यम्? अतएव निरन्तरं सन्देहेन ते युद्धमेव कुर्वन्ति, मानसयुद्धं। निरन्तरं सन्देहः जायते। ते सन्देहं निराकृत्य अस्तु अहं विश्वसिमि इति असकृत् ब्रुवते। तदर्थं किमपि आदेशाः सन्ति, केचन आदेशाः सन्ति। अन्यमतद्वेषोऽपि अस्ति। अन्यमतद्वेषः अतिमुख्यः, अतिप्रधानभूतः तेषाम्।
अन्यमतद्वेषेण विना तस्मिन् विश्वासं करोमि तस्मिन् विश्वसिमि इति कथं प्रतिपादयति? विश्वासस्तु हृदयविषयः, किन्तु हृदये विश्वासः न तिष्ठति, किं कार्यम्? युक्तिविरुद्धत्वात् कथं तिष्ठति विश्वासः? अत एव एमोशनल अटैचमेंट कार्यं, ब्लाइंड अटैचमेंट। ब्लाइंड इत्युक्ते अंधतया तत् दृढाग्रहेण अंगीकारः, अंधतया दृढाग्रहेण अंगीकारः, अन्यस्य द्वेषः, दृढाग्रहेण अंगीकारः अन्यस्य द्वेषः, तत् विश्वाससूचक केषाञ्चित् कर्मणाम् आचरणम्। भानुवारे अथवा शुक्रवारे तस्य कृत्वात् किमपि प्रार्थनां कुर्यात्, असकृत् ब्रूयात्, चर्च संस्थायै दानं कुर्यात् इत्यादिकं किमपि सन्ति। केचन कमाण्ड्मेण्ट्स् इति सन्ति, आदेशाः, तान् आदेशान् मध्ये मध्ये पालयेत्। विग्रहपूजां न करोमि इत्यादिकं। तेन किं भवति? विश्वासः दृढीभवति। विश्वास इत्युक्ते लायल्टी इति वक्तव्यम्। एतदेव अङ्गीकरोमि इति। अस्तु, तेन किं भवति? मरणात् परं शाश्वतं स्वर्गं जायते, शाश्वतं स्वर्गं गच्छति इति। अत्र तु कर्मानुगुण्येन फलमिति अनेक जन्मानि अनेक लोकाः सिद्ध्यति, अनेक लोकाः एव सिद्ध्यति, अनेक लोकत्व सिद्धान्तः एव सिद्ध्यति। कुतः? कर्म प्राधान्यं तेषाम्। अत एव ये मूर्खाः आल् रिलीजन्स् आर् सेम् इति वदन्ति, ते परममूर्खाः, न तु सामान्यमूर्खाः, परममूर्खा इत्येव वक्तव्यम्। तेषां सिद्धान्तम् अविगणय्य वदन्ति। तेषां सिद्धान्तः कः इति अविचार्य यत्किञ्चित् वदति। भ्रममात्रमेव, भ्रम एव प्रचारं कुर्वन्ति सर्वेपि। ये सन्यासी वा भवतु, अवतारपुरुषो वा भवतु, ज्ञानी वा भवतु, सर्वेपि मूर्खाः एव, अस्मिन् विषये मूर्खाः एव। अन्यसिद्धान्तम् अविज्ञाय यत्किञ्चित् ब्रुवन्ति। एवं किल? को अर्थः? अत एव हैन्दवाः मूर्खाः जाताः एतत् सिद्धान्तम् अङ्गीकृत्य। सर्वाणि मतानि समानानि, एकरूपाणि इति अविचार्य अङ्गीकृत्य भ्रान्तिग्रस्ताः, भ्रान्ताः सन्ति। भ्रान्तौ एव जीवन्ति अधुनापि। भ्रान्तिं त्यक्तुं विरोधं कुर्वन्ति, दृढम् आग्रहेण भ्रान्तौ स्थातुमिच्छन्ति, दृढाग्रहेण भ्रान्तौ स्थातुमिच्छन्ति। अस्तु, अत्र पश्य, अनेक प्राणिकर्म फलोपभोगयोग्य। कुत इति चेत् तेषां मते कर्म प्राधान्यं नास्ति इति एतदपि ते नावगच्छन्ति। ते अस्मत् सिद्धान्ते यदस्ति तत् तेषां mateषु आरोप्य उपदिशन्ति। तेषां मतः कर्म प्राधान्यं नास्ति, केवल विश्वासं। तेन एतदेव न जानन्ति अस्मत् गुरवः। अविज्ञाय यत्किञ्चित् भ्रान्तिमेव प्रचारयन्ति। किं कार्यं? ते निराकुर्वन्ति। तेषां सिद्धान्तं जानीम इति सूचिते सति ते विरोधं कुर्वन्ति। किमर्थं ज्ञानम्? अस्मत् सिद्धान्ते सर्वमप्यस्ति। तेषां तर्कं पश्य। हिन्दूमते सर्वमतानां सर्वसिद्धान्तानाम् उपदेशः अत्र हिन्दूमते अन्तर्गतो भवति। अत एव एकेन हिन्दूमतेन अधीतेन सर्वाण्यपि मतानि अधीतानि भवन्ति, सर्वे सिद्धान्ताः विदिता भवन्ति। एकेनैव हिन्दूमतसिद्धान्तेन ज्ञातेन सर्वे अपि सिद्धान्ताः विदिताः भवन्ति, ज्ञाताः भवन्ति। तेन हिन्दूमते यदस्ति तदेव पठित्वा तेषु आरोप्य उपदिशन्ति। एतत् सर्वं भ्रान्तिविलासः न चेत् को अन्यः? भ्रान्तिविडम्बना एव। भ्रान्तिविलासः न चेत्, भ्रान्तिविडम्बनं न चेत् किमन्यत्?
भ्रान्तेः विडम्बनमेव हिन्दूमतसिद्धान्तो अभूत्। अद्वैतनाम्ना भ्रान्तिविलासः एव भ्रान्तेः ताण्डवः एव दृश्यते अद्वैतिषु। सर्वमतानानि समानानि एकरूपाणि इति ये वदन्ति तेषु भ्रान्तेः ताण्डवः एव दृश्यते। यावत्ते तेषां सिद्धान्तं स्पष्टं न पठन्ति तावदयं भेदः नावगम्यते। अत एव अस्मत् सिद्धान्तम् आरोप्य तेषु आरोप्य उपदिशन्ति। अयं भ्रान्तिः न नश्यति। यावत् तेषां सिद्धान्तं सम्यक् विचार्य नावगच्छन्ति तावत् इयं भ्रान्तिः नापगच्छति। अस्मत् हिन्दुषु सर्वत्र अयमेव भ्रान्तिः प्रसिद्धो भवति। हिन्दुषु गुरुषु सन्यासिषु सामान्यजनेषु सर्वजनेषु अत्यन्त प्रसिद्धः। कियान् प्रसिद्धः इत्युक्ते तत् पुनर्विमर्श कर्तुं पुनरवलोकनं कर्तुं ते निराकुर्वन्ति। साग्रहं निराकुर्वन्ति। तत् पुनरवलोकनं करोतु, पुनर्विचारं करोतु इति पुनर्विचाराय न सिद्धाः, निराकुर्वन्ति पुनर्विचारं। किं कार्यम् एते? आत्मवञ्चकाः, आत्मद्रोहिणः, भ्रान्ताः। हैन्दवाः सर्वेपि गुरवः, पंडिताः, विद्वांसः, सामान्यजनाः सर्वेपि भ्रान्ताः, दुराग्रहिणः, अज्ञानग्रस्ताः, आत्मवञ्चकाः, आत्मद्रोहिणः। कदा पठन्ति कदा जानन्ति। तेषां मते विश्वासप्राधान्यं कर्म नास्ति। अत्र पश्य, यथा शास्त्रसमयो जातः एकनिमेषमस्ति। अनेक प्राणिकर्म फलोपभोगयोग्य प्राणिनः जीवाः अनेके सन्ति, कर्माणि अनेकानि सन्ति, तेन फलानि अनेकानि सन्ति। अनेकानि इत्युक्ते संख्यामात्रे अनेकमिति न, वैविध्यमप्यस्ति। अनेक इत्युक्ते वैविध्यमस्ति, विविधता अस्ति तत्र। अतएव विविधफलानाम् उपभोगयोग्यं कदा भवति? यदा लोकाः अनेके भवन्ति, शरीराणि अनेकानि भवन्ति। शरीराणि अनेकानि, लोकाः अनेकाः, लोकाः अनेके भवन्ति, शरीराणि अनेकानि भवन्ति। तत्र विविधप्रसङ्गाः अपि अनेके भवन्ति। तदैव तद् युज्यते। अतएव योग्य अनेकाधिष्ठानवत्। अनेक अधिष्ठानम् इत्युक्ते अनेक वासाः, अनेक स्थानानि। स्थानमित्युक्ते लोक एव। नेनु अनेक अधिष्ठानवत् मित्य अनेक लोक। अनेक अधिष्ठानम् इत्युक्ते अनेक प्रसङ्गाः, अनेक सन्दर्भाः। तत्र अनेक अधिष्ठानवत् लोकदेह निर्माणेन। अनेक स्थानवत् इत्युक्ते कथं वक्तव्यम्? अनेक स्थानानि यस्मिन् सन्ति। लोकेषु अनेक स्थानानि सन्ति, एकस्मिन् लोके अपि स्थानानि अनेकानि सन्ति। कुतः? कर्मभेदो अस्ति। अतएव अनेक लोकाः, अनेक देहाः सन्ति, तेषां निर्माणेन लिङ्गेन। तादृश लोकानां देहानां निर्माणं कः कर्तुं शक्नोति? जीवमात्रः कर्तुं शक्नोति किम्? यो सर्वज्ञः भवति स एव कर्तुं शक्नोति। अतएव तादृश सर्वज्ञः ईश्वरः अस्ति इति अनेन लिङ्गेन सिद्ध्यति। आयता? अस्मत् कर्मप्राधान्यं कुत्रचित् वक्तव्यम्, अत्र वक्तव्यं प्राप्तम्, अतएव उक्तं मया। यद्यपि कटुवचनैरुक्तं, किन्तु वक्तव्यं कदाचित् वक्तव्यमेव। कुत इति चेत् तेषां दुराग्रहः तैः त्यक्तव्यः। त्यक्त्वा शास्त्रं पठितव्यं। तेषां शास्त्रं पठित्वा भेदः अवगन्तव्यः। अस्तु, ओम शान्तिः शान्तिः शान्तिः।